मित्राणि नमस्कारः। षोडशः अभ्यासः प्रचलति। एतस्य द्वितीयं भागम् इदानीं पठामः। प्रथमम् अत्र वयं पठामः यत् यस्मिन् अङ्गे प्रहारः, ग्रहणम् अथवा ताडनं भवति तस्मिन् अङ्गे अपि सप्तमी विभक्तिः भवति। उदाहरणार्थं यथा सैनिकः चोरं कण्ठे गृहीतवान्। गृहीतवान् अर्थात् ग्रहणं कृतवान्। सैनिकः कस्मिन् अङ्गे गृहीतवान्? सम्यक्, सैनिकः कण्ठे गृहीतवान्। अत्र कण्ठः इति अङ्गस्य ग्रहणम् अस्ति, अतः एव अत्र कण्ठे इति सप्तमी विभक्तेः प्रयोगः भवति। एवमेव अग्रिमं वाक्यं पश्यन्तु। आरक्षकः शत्रुं पादयोः प्रहृतवान्। प्रहृतवान् अर्थात् प्रहारं कृतवान्। अत्र आरक्षकः कयोः अङ्गयोः उपरि प्रहारं करोति? समीचीनम्, आरक्षकः पादयोः प्रहारं करोति। अत्र पादद्वयस्य उपरि प्रहारः अस्ति, अतः एव पादयोः इति सप्तमी विभक्तेः प्रयोगः भवति। अधुना अधोलिखितानां रिक्तस्थानानां पूर्तिं कुर्वन्तु। पूरणीयानां पदानां मूलशब्दाः कोष्ठके सन्ति। प्रथमम् अस्ति बालकः बालकं गृहीतवान्। गृहीतवान् अर्थात् ग्रहणं कृतवान्। बालकः किं गृहीतवान्? एतस्य प्रश्नस्य उत्तरं ज्ञातुं कोष्ठके लिखितं शब्दं पश्यामः। कोष्ठके केश इति शब्दः अस्ति। वाक्ये ग्रहणं कृतवान् इति विषयः अस्ति, अतः केश इति शब्दस्य सप्तमी विभक्तेः पदं रिक्तस्थाने पूरयामः। केशाः सर्वदा बहवः भवन्ति, अतः एव केशेषु इति बहुवचनस्य पदं रिक्तस्थाने पूरयामः। बालकः बालकं केशेषु गृहीतवान् इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति न ताडयितव्यम्। न ताडयितव्यम् अर्थात् ताडनं न कर्तव्यम्। ताडनम् अपि प्रहारः एव भवति, अतः तस्य योगे सप्तमी विभक्तेः पदं प्रयोक्तव्यम्। कोष्ठके उदर इति शब्दः अस्ति, अतः उदरे इति सप्तमी विभक्तेः पदं रिक्तस्थाने स्थापयामः। उदरे न ताडयितव्यम् इति वाक्यं भवति। तृतीयं वाक्यम् अस्ति रामः बाणेन रावणस्य प्राहरत्। प्राहरत् अर्थात् प्रहारं कृतवान्। अत्रापि प्रहारस्य विषयः अस्ति, अतः कोष्ठके स्थितस्य कण्ठ इति शब्दस्य सप्तमी विभक्तेः पदं कण्ठे इति रिक्तस्थाने पूरयामः। रामः बाणेन रावणस्य कण्ठे प्राहरत् इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति गृहीत्वा अयं युद्धः प्रवृत्तः। कोष्ठके केश इति शब्दः अस्ति। गृहीत्वा इति शब्दस्य योगः अपि अस्ति, अतः केशेषु इति पदं रिक्तस्थाने स्थापयामः। केशेषु केशेषु गृहीत्वा अयं युद्धः प्रवृत्तः इति वाक्यं भवति। पञ्चमं वाक्यम् अस्ति रावणः जटायुं प्रहृतवान्। अत्र पक्ष इति शब्दस्य सप्तमी विभक्तेः रूपं रिक्तस्थाने स्थापयामः। रावणः जटायुं पक्षेषु प्रहृतवान् इति
वाक्यं भवति। अन्तिमं वाक्यम् अस्ति भीमः राक्षसं वृक्षेण ताडितवान्। शिरस् इति शब्दः कोष्ठके अस्ति। ताडितवान् अर्थात् प्रहारं कृतवान् इति एषः अर्थः अपि वाक्ये अस्ति। अतः शिरस् इति शब्दस्य सप्तमी विभक्तेः पदं रिक्तस्थाने स्थापयामः। भीमः राक्षसं वृक्षेण शिरसि ताडितवान् इति वाक्यं भवति। अधुना वयं पठिष्यामः यत् समयबोधकेषु पदेषु अपि सप्तमी विभक्तिः भवति। अधोलिखितं वाक्यं ध्यानेन पठन्तु। प्रातःकाले अहं 5 उत्तिष्ठामि। अस्मिन् वाक्ये समयबोधकं पदं किमस्ति? आम्, सम्यक्। अत्र पदद्वयं समयबोधकम् अस्ति। प्रथमम् अस्ति प्रातःकाले इति, द्वितीयम् अस्ति 5 इति। द्वयोः अपि समयबोधकयोः पदयोः का विभक्तिः अस्ति? साधु साधु, उभयत्र सप्तमी विभक्तिः अस्ति। अत्र किमर्थं सप्तमी विभक्तिः भवति इति विचारयामः। यदि वयं कस्मिंश्चित् समये काञ्चित् क्रियां कुर्मः तर्हि समयबोधके पदे सप्तमी विभक्तिः भवति। यथा अहं प्रातःकाले 5 उत्तिष्ठामि। अत्र उत्तिष्ठामि इति क्रिया अस्ति, अर्थात् उत्थानं करोमि। प्रातःकालः 5 च इति उत्थानसमयः अस्ति। पदद्वयमपि समयबोधकम् अस्ति। अतः एव द्वयोः पदयोः सप्तमी विभक्तिः अस्ति। मित्राणि, इदानीम् अधोलिखितानि पदानि प्रयुज्य निजदिनचर्यां लिखत। एतानि पदानि सन्ति: प्रातःकाले, 7:30, 10, 12:30, 1, सायङ्काले 5, 7, रात्रौ 10। अधुना एतानि पदानि उपयुज्य स्वदिनचर्यां लिखामः। प्रथमं पदम् अस्ति प्रातःकाले। प्रातःकाले भवान् किं करोति? प्रातःकाले अहं 6 उत्तिष्ठामि इति वाक्यं भवति। अनन्तरं समयबोधकं पदम् अस्ति 7:30 इति। भवान् कदा विद्यालयं गच्छति? अस्य उत्तरे वाक्यं भवति अहं 7:30 विद्यालयं गच्छामि। भवान् कदा उपाहारं करोति? अहं 10 उपाहारं करोमि। भवान् कदा विद्यालयात् गृहम् आगच्छति? अहं 12:30 विद्यालयात् गृहम् आगच्छामि। भवान् मध्याह्ने कदा भोजनं करोति? अहं मध्याह्ने 1 भोजनं करोमि। भवान् कदा क्रीडति? अहं सायङ्काले 5 क्रीडामि। भवान् कदा गृहकार्यं करोति? अहं 7 गृहकार्यं करोमि। भवान् रात्रौ कदा भोजनं करोति? अहं रात्रौ 8 भोजनं करोमि। भवान् रात्रौ कदा शयनं करोति? अहं रात्रौ 10 शयनं करोमि। एवं प्रकारेण वयं पश्यामः यत् उपरि लिखितेषु वाक्येषु सर्वत्र कालबोधकानि पदानि सप्तम्यां विभक्तौ सन्ति। इदानीं वयं पठिष्यामः यत् यः यस्मिन् कार्ये कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः भवति तस्मिन्
सप्तमी विभक्तिः भवति। कुशलः, निपुणः, प्रवीणः तथा पण्डितः एतेषां शब्दानां प्रयोगः विशेषणरूपेण भवति। अधुना एतेषां शब्दानां प्रयोगं पश्यामः। अहं भोजनस्य पाचने कुशला। मम मित्रं श्लोकगायने निपुणः। मित्राणि, अत्र प्रथमं वाक्यम् अस्ति अहं भोजनस्य पाचने कुशला इति। पाचने अर्थात् पाकक्रियायाम्। अहं पाचनम् इति क्रियां कर्तुं कुशला अस्मि। अतः एव पाचने इति सप्तमी विभक्तेः प्रयोगः भवति। उपर्युक्ते प्रथमे वाक्ये कुशला इति शब्दः किमर्थं प्रयुक्तः अस्ति? आम्, सम्यक्। यतः पाचनम् इति क्रियायाः कर्ता काचित् स्त्री अस्ति। वयं जानीमः यत् विशेषणशब्दानां प्रयोगः लिङ्गभेदानुसारं भवति। अतः एव कुशला इति शब्दस्य स्त्रीलिङ्गे कुशला इति स्त्रीलिङ्गरूपस्य प्रयोगः कृतः। अस्मिन् वाक्ये यदि पुल्लिङ्गस्य कर्ता भवति तर्हि कुशला इत्यस्य स्थाने कुशलः इति पुल्लिङ्गपदस्य प्रयोगं करिष्यामः। एवमेव अग्रिमम् उदाहरणं पश्यन्तु। मम मित्रं श्लोकगायने प्रवीणः। मित्रं श्लोकगायनम् इति क्रियां कर्तुं प्रवीणः अस्ति। अतः एव श्लोकगायने इति सप्तमी विभक्तेः प्रयोगः भवति। अत्र श्लोकगायनम् इति क्रियायाः कर्ता कश्चित् पुरुषः अस्ति। अतः एव प्रवीणः इति पुल्लिङ्गरूपस्य प्रयोगः कृतः। अधुना रिक्तस्थानानां पूर्तिं कुर्वन्तु। कोष्टकेषु प्रदत्तानां मूलशब्दानां साहाय्येन रिक्तस्थानानि पूरणीयानि। प्रथमं वाक्यम् अस्ति मम सखी। अस्मिन् वाक्ये सखी इति स्त्रीलिङ्गस्य कर्ता अस्ति। अतः एव उपर्युक्तविशेषणपदानां स्त्रीलिङ्गरूपाणां प्रयोगं कुर्मः। अत्र कोष्टके वाहनचालन इति मूलशब्दः अस्ति। रिक्तस्थाने अस्य प्रयोगः यदि वयं कुशलः इति विशेषणेन सह कुर्मः तर्हि किं वाक्यं भवति? आम्, शोभनम्। मम सखी वाहनचालने कुशला इति वाक्यं भवति। वाक्ये कुशलतायाः विषयः आगतः अस्ति। अतः रिक्तस्थाने वाहनचालन इति शब्दस्य सप्तम्यन्तं वाहनचालने इति पदं पूरितम्। एवमेव अस्मिन् वाक्ये निपुणप्रवीणशब्दयोः अपि प्रयोगं कर्तुं शक्नुमः। मम सखी वाहनचालने कुशला अथवा निपुणा अथवा प्रवीणा इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति श्रीकृष्णः। अस्मिन् वाक्ये श्रीकृष्णः इति पुल्लिङ्गस्य कर्ता अस्ति। अतः एव उपर्युक्तविशेषणपदानां पुल्लिङ्गस्य रूपाणां प्रयोगं कुर्मः। श्रीकृष्णः कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति। कोष्टके वंशीवादन इति शब्दः अस्ति। वाक्ये कुशलता इत्यादि विशेषणशब्दाः आगताः। अतः वंशीवादने इति सप्तमी विभक्तेः पदं रिक्तस्थाने पूरयामः। श्रीकृष्णः वंशीवादने
कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति अर्जुनः। अर्जुनः इति पुल्लिङ्गकर्तुः अनुसारं रिक्तस्थाने उपर्युक्तविशेषणशब्दानां प्रयोगम् एवं कुर्मः। अर्जुनः कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति। अधुना कोष्ठकस्थ धनुर्विद्याशब्दस्य सप्तम्यन्तं धनुर्विद्यायाम् इति पदं रिक्तस्थाने पूरयामः। अर्जुनः धनुर्विद्यायां कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति रहीमः। उपर्युक्तविशेषणशब्दानां प्रयोगेण वाक्यं भवति रहीमः कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति। साहित्यसृजनम् इति कर्मणि रहीमः कुशलः अस्ति। अतः एव साहित्यसृजने इति सप्तमी विभक्तेः प्रयोगः रिक्तस्थाने भवति। रहीमः साहित्यसृजने कुशलः अथवा निपुणः अथवा प्रवीणः अथवा पण्डितः इति वाक्यं भवति। अन्तिमं वाक्यम् अस्ति राधिका। राधिका तबलावादनम् इति कर्मणि कुशला अथवा निपुणा अथवा प्रवीणा अथवा पण्डिता अस्ति। अतः एव तबलावादने इति सप्तम्यन्तपदस्य प्रयोगः रिक्तस्थाने कुर्मः। राधिका तबलावादने कुशला अथवा निपुणा अथवा प्रवीणा अथवा पण्डिता इति वाक्यं भवति। इदानीं वयं पठिष्यामः यत् यस्मिन् अभिलाषः, अनुरागः, स्नेहः, आसक्तिः, अनादरः भवति तत्र सप्तमी विभक्तिः भवति। उदाहरणार्थं यथा शत्रौ अपि अनादरः मा भवेत्। अत्र यस्मिन् अनादरः मा भवेत् सः कः अस्ति? समीचीनं, सः शत्रुः अस्ति। वाक्ये अनादरस्य विषये उक्तम् अस्ति। अतः एव शत्रौ इति सप्तमी विभक्तेः प्रयोगः भवति। एकम् उदाहरणम् इतोपि पश्यामः। दुष्यन्तस्य शकुन्तलायाम् अनुरागः अस्ति। दुष्यन्तस्य यस्याम् अनुरागः अस्ति सा शकुन्तला अस्ति। वाक्ये अनुरागस्य विषये उक्तम् अस्ति। अतः एव शकुन्तलायाम् इति सप्तमी विभक्तेः प्रयोगः कृतः अस्ति। अधुना भवन्तः अधोलिखितानां रिक्तस्थानानां पूर्तिं कुर्वन्तु। प्रथमम् अस्ति बालकस्य अभिलाषः। वयम् आरम्भे ज्ञातवन्तः यत् यस्मिन् अभिलाषः भवति तस्मिन् सप्तमी विभक्तिः भवति। अत्र बालकस्य यस्मिन् अभिलाषः अस्ति तत् किमस्ति? तत्तु आम्रफलम् अस्ति। तर्हि किं पदं रिक्तस्थाने पूरयामः? समीचीनम्, आम्रफले इति पदं रिक्तस्थाने पूरयामः। बालकस्य आम्रफले अभिलाषः अस्ति। अतः एव आम्रफले इति सप्तमी विभक्तेः प्रयोगं कुर्मः। द्वितीयम् अस्ति प्रजानाम् अनुरागः अस्ति। प्रजानाम् अनुरागः यस्मिन् अस्ति सः कः अस्ति? सम्यक्, सः राजा अस्ति। सः राजा अस्ति इति कथं ज्ञातम्? यतः कोष्ठके
राजा इति पदस्य मूलशब्दः राजन् इति अस्ति। तर्हि रिक्तस्थाने किं पदम् आगच्छेत्? समीचीनं, राजनी इति पदं रिक्तस्थाने आगच्छति। यस्मिन् अनुरागः भवति तस्मिन् सप्तमी विभक्तिः भवति। अतः एव राजनी इति पदं रिक्तस्थाने पूरयामः। प्रजानां राजनि अनुरागः अस्ति इति वाक्यं भवति। तृतीयं वाक्यम् अस्ति धेनोः स्नेहः अस्ति। धेनोः कस्मिन् स्नेहः अस्ति? कोष्ठके वत्स इति शब्दः अस्ति। अतः धेनोः वत्से स्नेहः अस्ति। धेनोः वत्से स्नेहः अस्ति इति वाक्यं भवति। यस्मिन् स्नेहः भवति तत्रापि सप्तमी विभक्तिः भवति। अतः एव वत्से इति सप्तम्यन्तं पदं रिक्तस्थाने पूरयामः। अग्रिमं वाक्यम् अस्ति मम आसक्तिः अस्ति। अत्र रिक्तस्थाने संस्कृते इति पदं पूरयामः। यतः यस्मिन् आसक्तिः भवति तस्मिन् अपि सप्तमी विभक्तेः प्रयोगः भवति। अत्र यस्मिन् आसक्तिः अस्ति तत् संस्कृतम् अस्ति। अतः एव संस्कृते इति सप्तमी विभक्तेः प्रयोगं रिक्तस्थाने कुर्मः। अन्तिमं वाक्यम् अस्ति तस्य तीव्रः अभिलाषः अस्ति। अत्र वायुयान आरोहणे इति सप्तमी विभक्तेः पदं स्थापयामः। यतः यस्मिन् अभिलाषः भवति तत्रापि सप्तमी विभक्तिः भवति इति वयं पूर्वं पठितवन्तः। अत्र यस्मिन् अभिलाषः अस्ति तत् वायुयान आरोहणम् अस्ति। अतः तस्य वायुयान आरोहणे तीव्रः अभिलाषः अस्ति इति वाक्यं भवति। एवं प्रकारेण अस्मिन् भागे अपि वयम् अनेकेषु अर्थेषु सप्तमी विभक्तेः विषये पठितवन्तः। द्वितीयः भागः अत्र समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।